नमो नमः। एकं सुवचनं समायाति शतोपदेश प्रबंधे यदेव कथितमस्ति न दूतभावं भजेत असतः असतः कृते दूतभावं न भजेत। अर्थात कस्य कृते दूतभावं भजेत? सत्यशीलस्य जनस्य कृते एव दूतभावं यदि भजते तत्र दोषः नास्ति। यथा श्रीकृष्णेन एव कृतः आसीत् पाण्डवानां कृते एव युधिष्ठिरस्य अनुरोधेन सः गतः आसीत् दुर्योधनस्य समीपे। एतत् सत्यं यत् दुर्योधनेन तं प्रति सद्व्यवहारः न प्रदर्शितः। ते श्रीकृष्णं एव बद्धुम् आगतः, किन्तु दुःखेन सर्वे बद्धाः जाताः। अतः अस्माभिः दूतभावः चेत् करणीयः अस्ति, तदा सत्यशीलस्य जनस्य कृते असतः जनस्य कृते न। एवं कथयित्वा अहं प्राणानन्दरथः विररामि। नमो नमः।